अद्वैतवास्तवमते प्रणमज्ञानानां सम्पादनाय धृतमानसिंहरूपं प्रह्लादपोषणरतं प्रणतैकवश्यं देवं मुदा कमपि नौमि कृपासमुद्रम् नदजनवचनहृदत्वप्रकाशकालस्य दैर्घ्यमसहिष्णुः आविर्बभूवा तरसाय स्तम्भान्नौमि तं महाविष्णुं वक्षोविधारणं यश्चक्रे हार्दं तमोहन्धुं शत्रोरपि करुणाब्धिं नरहरिवपुषं नमामि तं विष्णुं रिपुहृदयस्थितराजसगुणो मेवा शृङ्मीशेण कराजग्रे दत्ते यस्तं वन्दे प्रह्लादपूर्वभाग्यनिचयमहं प्रह्लादं प्रणमञ्जनपङ्कजे कुर्वन्ति दिविशतो ह्यन्ये प्रह्लादं चित्रं कुरुते नमामि यमस्तमहम् शरदिन्दुकुन्दधवलं करजप्रविदारितासुराधीशं चरणाम्बुजरदवाक्यं तरसैव हृदं प्रकुर्वदहमीडे मुखेन रौद्रो वपुषा च सौम्यसन्कञ्जनार्तं प्रकटीकरोषि भयस्य कर्ता भयहृत्यमेव ध्याख्या प्रसिद्ध्य रसंशयाबोध